नमस्कारः, स्वागतमिति भवतां सर्वेषाम् अस्मिन् संस्कृतवार्ता प्रसारिणे। अहमस्मि सत्यप्रिया। सम्प्रति अद्यतन वार्ताः। भारतीय विज्ञान परिषदः पञ्चदिनात्मकं सम्मेलनम् अद्य भुवनेश्वरे समारभते। विज्ञान प्रवृद्धि माध्यमेन, महिलानां योगदान माध्यमेन च सर्वसमावेशक कल्पकतायै प्रामुख्येन अवधीयमानम् इदं नवमं सम्मेलनं प्रधानमन्त्रिणा डॉ मनमोहन सिंहेन उद्घाट्यते। देश विदेशेभ्यः समवेतानां प्रज्ञावतां वैज्ञानिकानां महत्तम परिष्ट्रूपमिदं आयोजनम् आलक्ष्य सर्वं सुव्यवस्थितम्। सम्मेलनेऽस्मिन् 20 संख्याकैः नोबेल बहुमान विजेतृभिः सह प्रायेण 15 शतं वैज्ञानिकाः सहभागम् आवहन्ति। भारतस्य प्रक्षेपास्त्रक्षमतायाः प्रदर्शनम्, रक्षानुसन्धान विकास संगठन द्वारा च समाजहिताय यूरेनियम द्रव्यस्य इतरस्रोत्रसां च संवर्धन प्रयासाः अस्य सम्मेलनस्य वैशिष्ट्यं वर्धिष्यति। अंतरिक्ष विज्ञान क्षेत्रे राष्ट्रेण विहित प्रगतये राष्ट्रपतिना प्रतिभा देवी सिंह पाटिल महाभागया भारतस्य अंतरिक्ष वैज्ञानिकाः प्रकीर्तिताः। सा गतवासरे आन्ध्रप्रदेशे श्रीहरिकोटा प्रक्षेपास्त्रक्षेपण केन्द्रम् अवलोकितवती। तत्र सतीश धवनान्तरिक्ष केन्द्रस्य नूतनः अभियान नियन्त्रण कक्षः राष्ट्रपतिना राष्ट्राय समर्पितः। अवसरेऽस्मिन् भाषमाणा राष्ट्रपति महाभागा राष्ट्रस्य अन्तरिक्ष कार्यक्रमं प्रशंसितवती। दूरचिकित्सा, दूरशिक्षण व्यवस्थे इव दूरकृषिव्यवस्थाम् अपि विकासयितुम् अन्तरिक्षप्रविधेः उपयोगाय तया प्रचोदितम्। तत्र आयोजिते एकस्मिन् समारम्भे राष्ट्रपतिना वर्षत्रयपूर्वीयैः इस्रो पारितोषिकैः 20 वैज्ञानिकाः बहुमानिताः। चीनदेशे शंघाई स्थितः भारतीय कूटनयिकः गतशनिवासरे एकस्मिन् न्यायालये उत्पीडितः। तच्चानुसृत्य भारत प्रशासनेन चीनदेशीयाधिकारिणां पुरस्तात् परिदेवितम्। स्थानिक व्यापारिभिः निगृहीतं भारतीय जनद्वयं विमुक्तौ असौ न्यायालयेन उपस्थितः आसीत्। उत्पीडनकारणात् अवस्थतां गतः असौ 46-वर्षीयः एस बालचंद्रन अनन्तरं रुग्णालयं प्रापितः। भारत प्रशासनेन घटनामेनाम् अनुसृत्य शांघाई नगरीयाणां चीनाधिकारिणां नवदिल्लीस्थानां च चीनाधिकारिणां पुरस्तात् परिदेवनं विहितम्। अत्रांतरे विदेश व्यवहार मंत्री एस एम कृष्णः व्यज्ञापयत् यत् प्रशासनस्य रोष प्रकाशनम् अनुसृत्य प्रकरणमेतत् समाहितम्। इंग्लैंड देशस्य वायव्य दिशि मैंचेस्टर स्थलीय 20-वर्षीय एको जनः अनुज बिडवे इत्यस्य भारतीय छात्रस्य हत्यायै गतवासरे निगृहीतः। कियारान स्टेपल्टन नामासौ न्यायालयेन 24-होरात्मके निग्रहणे प्रेषितः। अत्रांतरे पुणे नगरे मैंचेस्टर स्थलीयं वरिष्ठाधिकारी